ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीलिङ्गप्रकरणं स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र अनौपधालोपिनोऽन्यतरस्यामिति सूत्रस्य व्याख्याम् अर्थम् उदाहरणानि च वयं दृष्टवन्तः। तत्र अन्नन्तात् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात् पक्षे डाप् ङीप् निषेधौ इति सूत्रार्थः दृष्टः। ततः बहुराज्ञी बहुराजा बहुराज्ञौ बहुराजे बहुराजानौ इति मूले यानि उदाहरणानि दृष्टानि तानि सर्वाणि अपि साधितानि। ततः सूत्रम् आरब्धं प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति। अस्य सूत्रस्य पदविभागः सूत्रार्थश्च दृष्टः यत् प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे। सः आप सुपः परः न चेत्, नाम सः आप यदि सुपः परतः न भवति तर्हि तत्र उदाहरणं दृष्टं सर्विका इति। अत्र सर्वशब्दात् टापि सति सर्वा इति भवति। अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्यनेन तत्र अकच् टेः प्राक् भवति। अयम् अकच् प्रत्ययः भवति। अस्मिंश्च ककारः यः भवति सः प्रत्ययस्थः भवति। अतः अस्मात् पूर्वं विद्यमानस्य अकारस्य इकारादेशः एतेन सूत्रेण तत्र विधीयते। अतः सर्विका अत्रापि तदेव विशिष्टत्वात्, नाम सुप्रत्ययः आयाति तस्य हल्यादिना लोपः भवति, सर्विका इत्येव रूपं तत्र लभ्यते। ततः कारिका इति रूपं साधितं। तदनन्तरं दलप्रयोजनानि अस्माभिः अस्य कानिचन दृष्टानि कानिचन तु द्रष्टव्यानि वर्तन्ते। तत्र उक्तं यत् अतः किं नाम अकारस्य भवति इत्त्वं। तर्हि अतः इति नोच्येत यदि तर्हि अकारो वा अकारभिन्नः वर्णः वा कश्चन सर्वविधस्यापि वर्णस्य प्रकृते इत्त्वं भवति। सम्यक्। अतः तत्र इत्त्वं भवेत्। अतः नौका इत्यत्र नौ इत्यस्मात् स्वार्थे कप्रत्यये सति टापि च परतः ककारात् पूर्वं विद्यमानस्य औ इत्यस्यापि इत्त्वं स्यात्। निका इति अनिष्टं रूपं स्यात्। तत् न भवेत्। समीचीनम्। इत्येतदर्थम् अतः इत्युक्तं। ततश्च प्रत्ययस्थात् इति किमर्थमुच्यते इति चेत् तस्य प्रयोजनं शक्नोतीति शका इत्यत्र अस्माभिः दृष्टम्। अत्र शकधातोः अच् प्रत्ययः भवति, अदन्तत्वात् टाप् भवति। अत्र विद्यमानः यः ककारः सः ककारः प्रत्ययस्थः नास्ति। अतः तस्मात् प्राक्तनस्य अकारस्य अपि तत्र अकारस्य इत्त्वमपि तत्र न भवति इति। ततः असुपः किम् इति अग्रे प्रत्युदाहरणं दृष्टं। बहु परिव्राजका नगरी, बहवः परिव्राजकाः सन्ति यस्यां नगर्यां सा नगरी बहु परिव्राजका नगरी वर्तते इति। अतः तत्र नाम समासे यः सुब्लुक् जातः भवति
सः तत्र प्रत्ययलक्षणत्वेन आश्रितः भवति, जस् भवति, सः परिव्राजक इति शब्दात् परतः विद्यमानः जस् भवति। अतः समासात् अत्र टाप् प्रत्ययः विधीयते। प्रत्ययलक्षणत्वं समाश्रित्य अथवा प्रत्ययलक्षणद्वारा तत्र सुप् यः भवति सः लभ्यते, ततः परतः टाप् लभ्यते। अतः कृत्वा एव अत्र ककारात् पूर्वं विद्यमानस्य अकारस्य इकारादेशः न भवति इत्युक्तम्। अतः बहुपरिव्राजिका नगरी इति रूपं न स्यात्, बहुपरिव्राजका नगरी इत्येव स्यात्। तदर्थम् असुपः इति पर्युदासः न एषः न असुपः इति निषेधः वक्तव्यः इति। तस्माच्च सुपः परः न चेत् इति, सुपः परः न चेत् इति खलु व्याख्या तत्र कृता। असुपः इत्यत्र पञ्चमी भवति। असमर्थसमासश्च तत्र भवति इति उक्तं। नाम सः आप् सुपः परतः यदि न भवति तर्हि इत्युक्तम्। इति मूले अस्माभिः विमर्शः दृष्टः। इदानीं तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काः आसन् ताः एकवारं पठित्वा अग्रे गच्छामः। तत्र उक्तं बहुपरिव्राजकेति परिपूर्वात् व्रजेहणुल् बहवः परिव्राजकाः यस्यामिति बहुव्रीहिः सुपोलुकी बहुपरिव्राजकशब्दात् टाप् अत्राकारस्य कात् पूर्वस्य इत्वन्न प्रत्ययलक्षणेन आपः सुबपेक्षया परत्वात् न लुमता इति निषेधस्तु न तस्य लुमता लुप्ते प्रत्यये यदङ्गं तस्य कार्ये एव प्रवृत्तेः इत्वं तु टापि अनाङ्गकार्यम् इति नात्र तन्निषेधः। नाम टापि परतः इत्वम् अङ्गकार्यं न भवति, यतोहि टाप् अत्र अस्मात् अङ्गात् न विहितं वर्तते। टापे अङ्गत्वम् अस्य न भवति। जसन्निमित्तीकृत्य कदाचित् अङ्गत्वं स्यात्। सम्यक्। यदि तु असुपः इति पर्युदासः आश्रीयेत तर्हि बहुपरिव्राजकेति समुदायस्य सुभिन्नत्वात्, नाम पर्युदासस्य अर्थः भवति खलु तत्सदृशः तद्भिन्नः एवं खलु। अतः समुदायः यः भवति तस्य सुभिन्नत्वं भवति। सुभिन्नत्वात् आपः ततः परत्वात् इत्वं दुर्वारं स्यात्। नाम आप् ततः परतः न लभ्येत यदि परिदासनिषेधः अत्र आश्रीयेत। अतः प्रकृते इत्वं स्यादेव इति उद्ग्रन्थस्थः कश्चन विचारः अत्र ग्रन्थकारेण प्रस्तुतः। सम्यक्। सरलतया सामान्ये तु नाम मूले तु अत्र इदमेव अस्माभिः अवगन्तव्यं यत् लुप्तः नाम सुब्लुकियः जातः ततः तत्र प्रत्ययलक्षणे सति सुपः परतः आप् लभ्यते इति कृत्वा तत्र इत्वं न भवति। एवं खलु। यदि असुपः इति नोच्येत तर्हि सुपः परतः प्रत्ययलक्षणत्वेन लब्धः यः जस् तस्मात् परतः तत्र टापि सति तत्र इत्वं भवति स्म। अनिष्टं रूपं बहुपरिव्राजिका इति लभ्यते स्म, यत्तु नेष्टम्। सम्यक्। इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना तावत् एषः अतीतः यः पाठः सः अष्टमः पाठः आसीत्। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्य अस्य नवमः पाठः अस्माकं क्रमे तत्र अग्रे आरब्धो भवति। अस्मिन् नवमे पाठे तदेव व्याख्यामपि अनुसरन्तः प्रत्ययस्थात्कात् इत्यादि सूत्रे यानि प्रत्युदाहरणानि भवन्ति तेषां प्रत्युदाहरणानां विषये अधुना अत्र चर्चा करिष्यते। तत्र
पूर्वस्य किमिति इत्युच्यते। मूले उक्तं खलु। आम्, मूले ततः पूर्वमेकं प्रत्युदाहरणम् इतोपि उक्तमस्ति। आदौ तस्मिन् विषये वयं चर्चां करिष्यामः। किमुक्तं? कात् किं नन्दन इति। नाम कात् इति कुतः उच्यते इति। एवं खलु। अतः तत्र नन्दन इत्यत्र नदी इति धातोः, टु नदी इति धातुः भवति। तस्मात् ल्युट् प्रत्ययः विधीयते। एवं खलु। नदी इति तु भवति, अतः इदित्वा नुं भवति। इदितो नुं धातोः अग्रे पठिष्यते तत्सूत्रम् अस्माभिः। अतः न द नन् नैव नद् इति अस्ति खलु। न द नन्द् इति जायते। ल्युटः यु इत्यस्य स्थाने अनादेशः नन्द् नन्दन इति भवति। अत्र प्रत्ययः यः वर्तते अन् इति, तत्र अकारः प्रत्ययस्थः तु वर्तते, परन्तु यस्मात् पूर्वं सः अकारः अपेक्षितः सः ककारः नास्ति। सः प्रत्ययस्थः प्रत्ययस्थः अत्र ककारः एव नास्ति। अत्र तु अकारानन्तरं नकारः वर्तते। नकारात् पूर्वम् अकारः अस्ति, परन्तु अयम् अकारः कात् पूर्वः अपेक्षितः, न तु नकारात् पूर्वः अथवा ककारभिन्नात् वर्णात् पूर्वः। सम्यक्। अतः कृत्वा एव अत्र दकारोत्तरवर्ती यः अकारः भवति तस्य अकारस्य इत्वं न भवति। नन्दन इत्येव उच्यते। सम्यक्। अग्रे पूर्वस्य किम् इति कथयति। व्याख्याता अपि तत्र इङ्गितं करोति। मूले उक्तं पूर्वस्य किं परस्य मा भूत् इति। प्रत्ययस्थात् कात् पूर्वस्य इत्युक्तं खलु। तत्र प्रत्युदाह्रियते मूले कटुका इति। व्याख्याता कथयति एकादेशे कृते परस्य ह्रस्वस्य अभावात् पूर्वस्य इत्यर्थसिद्धम् इति प्रश्नः। पूर्वस्य किम् इति कथयति खलु। नाम एकादेशे कृते, कस्य एकादेशविषये कथयन्नस्ति व्याख्याता। एवं खलु। तत्र नन्दन, कारिका, सर्विका इत्यादिषु तु अस्माभिः अदन्तात् यदा टाप् विहितः तयोः टापोः अकारस्य टापश्च एकादेशः आ इति, नाम दीर्घ इत्याख्यः एकादेशः विहितः। एवं किल। तर्हि प्रकृते यदि कटुका इत्यत्र चिन्तयामः, कटु इति शब्दात् स्वार्थे कप् प्रत्ययः अग्रे कथयन्नस्ति। कटुशब्दात् नाम अस्य एतां पङ्क्तिं पश्चात् पश्यामः या पूर्वमुक्ता। तत्र एकादेशः कयोः मध्ये इति आदौ स्पष्टता भवतु। पश्यन्तु अग्रे। कटुशब्दात् स्वार्थे कः, का स्थितिः जाता। कटुका टाप्, कटुक आ सवर्णदीर्घः कटुका इति सिद्ध्यति खलु। ततः पूर्वस्य इत्यनुक्तौ अत्र सवर्णदीर्घात् पूर्वं वर्णाद् आङ्गस्य बलीयस्त्वात् अपवादत्वात् च द्वितीयककारात् उत्तरस्य अकारस्यापि आपिपरे इत्थं स्यादिति भावः। एवं खलु।
पश्यन्तु तत्र कटुक आ इत्यवस्थायाम् एकादेशः, इदानीं प्राक्तनपङ्क्तिं पश्यन्तु, एकादेशे कृते कटुक इत्यत्र ककारोत्तरवर्ती यः अकारः, टापः च यः आ इति वर्णः, तयोः द्वयोः एकादेशे कृते परस्य ह्रस्वस्याभावात्, परतः ह्रस्वः न लभ्यते, पूर्वस्य इति अर्थसिद्धम् इति प्रश्नः। एवं प्रश्नः क्रियते, नाम परतः ह्रस्वः एव न लभ्यते खलु कदापि सर्विका कारिका इत्यादिषु, यतोहि तस्य तु सवर्णदीर्घः भवति, स च न तत्र ह्रस्वः, ह्रस्वस्य एव अकारस्य भवति इति अतः इत्यनेनैव खलु स्पष्टीभवति। अतः पूर्वं यः वर्तते अकारः तस्य एव अत्र इत्वं स्फुटं भवति, परतः तु इत्थमत्र भवितुं नार्हति इति विषयः पूर्वस्य इति पदग्रहणाभावे अपि स्पष्टतां खलु याति। अतः का वा आवश्यकता वर्तते अत्र पूर्वस्य इति पदग्रहणस्य इति प्रश्नः, इति प्रश्नस्य आशयः वर्तते मूले उक्तस्य, कस्य पूर्वस्य किम् इति। परन्तु तथा नास्ति, समाधानमुच्यते। कटुशब्दात् स्वार्थे कः टाप् सवर्णदीर्घः इत्युक्तं खलु, इदानीम् अग्रे पश्यन्तु। पुनः ततः एकवारं चिन्तनपूर्वकं पठन्तु। पूर्वस्य इत्यनुक्तौ, नाम पूर्वस्य इति यदि नोच्येत, अत्र सवर्णदीर्घात् पूर्वं, नाम कटुक आ इत्यवस्थायां सवर्णदीर्घात् पूर्वं वारणादाङ्गस्य बलीयस्त्वात्, परिभाषा पठिता खलु शब्दाधिकारे, का वारणादाङ्गं बलीयः इति। वारणं कार्यं सवर्णदीर्घाख्यम् आङ्गकार्यापेक्षया, नाम इत्वापेक्षया बलीयस्त्वं भजते, नैव वारणादाङ्गं बलीयस्त्वात् अपवादत्वाच्च, सत्यं, वारणं कार्यम् अकसवर्णदीर्घः इति, आङ्गं कार्यम् इत्वम्, अतः वारणं सवर्णदीर्घाख्यं कार्यं, वारणं नाम वर्णं निमित्तीकृत्य जायमानं कार्यं वारणं कार्यं, वर्णान् निमित्तीकृत्य एकादेशादि कार्यं यत् तद् वारणकार्यं। सम्यक्, तर्हि प्रकृते वारणं कार्यं सवर्णदीर्घम्, आङ्गं कार्यं तु इत्वं। सम्यक्, अतः वारणादाङ्गं बलीयः इति परिभाषा बलात् कथयति इति आङ्गस्य बलीयस्त्वात् अपवादत्वाच्च, इत्वम् अपवादः अपि वर्तते सवर्णदीर्घस्य इति कृत्वा कथयति। द्वितीयककारात् उत्तरस्य अकारस्य, कटुक इत्यत्र ककारद्वयं वर्तते खलु, प्रथमककारस्य विषये नोच्यते, द्वितीयककारः यः वर्तते तस्मात् परतः यः वर्तते ह्रस्वः अकारः, तस्य अकारस्य आपि परे इत्वं स्यात्, एवं खलु। तथा चेत् का स्थितिः स्यात्, कटुक् इ आ, कटुकि आ गुणः स्यात्, कटुके सुप्रत्ययः स्यात्, सस्य ऋत्विसर्गे सति कटुकेः इति अनिष्टं रूपं स्यात्। अपेक्षितं किं, कटुका इति अपेक्षितम्, एवं खलु। अतः उक्तं किं, पूर्वस्य एव ककारात् पूर्वस्य एव अकारस्य ह्रस्वः वक्तव्यः, ककारात् परतः विद्यमानस्य अकारस्य तु ह्रस्वः न भवति इति उच्यते। समीचीनम् इति कश्चन विशेषः अस्मिन् प्रत्युदाहरणे तत्र भवति। ततः अग्रे कथयति, अतः इति तपरः किं राका इत्यस्ति। तत्र ह्रस्वस्य अकारस्य एव भवति, ककारात् पूर्वं विद्यमानः ह्रस्वः अकारः एव अपेक्षितः, दीर्घः वा प्लुतो वा एवं रीत्या यदि वर्तते तर्हि न, अतः तत्र उच्यते राका इति। व्याख्याता कथयति, कृताधारार्चिकलिभ्यः कः इति राधातोः औणादिकः कप्रत्ययः। सम्यक्,
उणादयो बहुलम् इति बहुलग्रहणात् केणः इति ह्रस्वो न। केणः ककारे परे अणः ह्रस्वः भवति इति उच्यते तेन सूत्रेण। अग्रे पठिष्यते समासप्रपञ्चने इदं सूत्रम्। अत्र ह्रस्वः प्राप्तः, परन्तु औणादीनां प्रत्ययानां बहुलग्रहणसामर्थ्यात् अत्र ह्रस्वः न भवति। ककारस्य च नेत्वं, कप्रत्ययः यः औणादिकः विहितः तस्य च इत्वमपि न भवति बहुलग्रहणसामर्थ्यात्। एवं खलु? लशक्वतद्धिते इत्यनेन इत्यर्थः। कथयति टाप्, तर्हि का स्थितिः जायते? राक टाप् राक आ, स्त्रीत्वं लोकात्, नाम अस्य शब्दस्य स्त्रीत्वं तु लोकादेव। कथयति कलाहीने सानुमतिः पूर्णे राकानिशाकरे इत्यमरः इति अमरकोशकारः कथयति। नाम एवं रीत्या निशाकरादिषु नैव तारकादिषु अर्थेषु राक इति शब्दः प्रयुज्यते। अतः अत्र ककारात् पूर्वं वर्तते आकारः दीर्घः, तदेव व्याख्याता कथयन्नस्ति। अत्र ककारात् पूर्वस्य दीर्घाकारत्वात् न इत्वमिति भावः। अत्र ककारात् पूर्वं दीर्घः आकारः वर्तते इति कृत्वा तस्य इत्वं न भवति इति तत्र उक्तं। सम्यक्। ततश्च अतः इति तपरकरणं किम् इति प्रत्युदाहरणविचारः अपि सम्पन्नः। अधुना अग्रे उच्यते मामकेति, नाम वार्तिकम् अग्रे वर्तते। तद् वार्तिकम् अस्माभिः अधुना पठनीयं वर्तते। वार्तिकं वर्तते एवं मामकनरकयोरुपसङ्ख्यानम् इति। वार्तिके द्वे पदे स्तः। मामकनरकयोः इति एकम्, उपसङ्ख्यानम् इति च अपरम्। मामकश्च नरकश्च, मामकञ्च नरकञ्च इति वा। मामकनरके अथवा मामकनरकौ, नरकं प्रायः नपुंसकलिङ्गे, तथा चेत् मामकनरके, तयोः मामकनरकयोः। सम्यक्। उपसङ्ख्यानं नाम वचनं कर्तव्यं। कोऽर्थः इति चेत् तत्र व्याख्यातारं पश्यामः। मामकनरकशब्दयोः कात् पूर्वस्य, अत्र निमित्तसप्तमी नास्ति, नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः अयं विषयः न भवति। विषये सप्तमी। कथयति मामकनरकशब्दयोः कात् पूर्वस्य, नाम मामक इति शब्दे नरक इति शब्दे च यः ककारः, तस्मात् ककारात् पूर्वस्य इत्वं वक्तव्यम् इत्यर्थः। नाम इत्वं कथनीयम् इति। अतः मामिकेति इति नाम उदाह्रियते तत्र मामिका। कथयति अग्रे कथम् एषः शब्दः सिद्धः भवति इति। ममेयम् इति विग्रहे, इयं मम इत्येतस्मिन् विग्रहे इत्यर्थः। युष्मदस्मदोरन्यतरस्याङ्खञ्च इति सूत्रम् अग्रे तद्धितेषु पठिष्यते। कथयति इत्यणि, नाम अस्मद्शब्दात् खञ् प्रत्ययः अण इति च भवति। तवकममकावेकवचनेति ममकादेशः नैव अण भवति, खञ् इति न अण इति प्रत्ययः भवति। युष्मद् अण इत्यवस्थायां तवकममकावेकवचने इत्यनेन ममक इति आदेशः अस्मद् इति शब्दस्य स्थाने भवति। युष्मद् इति शब्दः न अस्मद् इति शब्दः। का स्थितिः जायते? ममक अण। अग्रे कथयति आदिवृद्धिः। केन? तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः भवति। अतः मामक अण
यस्येति चैत्यनेन मामक इत्यस्य भसंज्ञा भवति नैव यचिभम् इत्यनेन भसंज्ञा भवति यस्येति च इत्यनेन मामक इत्यत्र ककारोत्तरवर्ती यः अकारः तस्य लोपः भवति मामक इति शब्दः लभ्यते कथयति अग्रे टाप् नाम स्त्रीत्वविवक्षायां टाप् प्रत्ययः भवति मामक टाप् मामक आ इति भवति सम्यक् अग्रे कथयति टिड्ढाणयद्वयसजगणे इत्यादिना ङीप्तुना एवं खलु नाम अणप्रत्ययः अन्ते अस्ति खलु अतः अण्णन्तलक्षणः ङीप् कुतः न प्रवर्तेत सूत्रं पठिष्यते अग्रे अचिरेण टिड्ढाणयद्वयसजगणे हिमात्रचतय ठक्ठैङ्कैं कोर्पः कथयति इत्यादिना ङीप्तु नाम एतेन ङीप् प्रत्ययस्तु न भवति कुतः केवलमामकनरकयोरुपसङ्ख्यानम् इत्यादिना संज्ञाछन्दसोः एव मामकशब्दात् ङीप् नियमात् इति एवं नाम तत्र केवलमामकनरकयोरुपसङ्ख्यानम् इति अग्रे पठिष्यते एकं वार्तिकम् अतः तत्र संज्ञाछन्दसोः एव मामकशब्दात् ङीप् प्रत्ययः भवति यत्र संज्ञात्वं नास्ति तत्र ङीप् न भवति तत्र तु टाबेव भवति इति भावः सम्यक् कथयति ततश्च अत्र अपि च आम् अग्रिमपङ्क्तेः पूर्वम् इदं कथयामि इमानि रहस्यानि टिड्ढाण इति सूत्रपठनवेलायाम् इतोपि स्फुटानि भविष्यन्ति सद्यः प्राक्तनः कश्चन संस्कारः यदि बुद्धौ वर्तते स्त्रीप्रत्ययानां तर्हि एतत् पङ्क्तिद्वयम् अत्रैव अवगन्तुं शक्यते क्लेशो नास्ति नावगतं चेदपि चिन्ता नास्ति अचिरेण अग्रे ज्ञास्यते कथयति ततश्च अत्र ककारस्य प्रत्ययस्थत्वाभावात् एवं खलु नाम मामक मामका इत्यत्र यः ककारः वर्तते सः तु प्रत्ययस्थः नास्ति सः तु अस्मद् इति शब्दस्य स्थाने विहितः ममक इति आदेशः तस्मिन् आदेशे विद्यमानः कश्चन ककारः वर्तते आदेशस्तु न प्रत्ययः भवति एवं खलु तदेव कथयति प्रत्ययस्थत्वाभावात् प्रत्ययस्थात् कात् इत्यप्राप्तौ वचनमिदं नाम प्रत्ययस्थात् कात् पूर्वः स्यात् इदाप्यसुपः इत्यनेन इत्वं न प्राप्तं परन्तु इत्वम् अपेक्षितम् अतः मामकनरकयोरुपसङ्ख्यानम् इत्यनेन इत्वं तत्र उक्तं मामिका इति रूपं सिद्धं भवति समीचीनम् कथयति ततश्चात्र अस्तु सिद्धं मामिका इति सिद्धम् अपरम् उदाहरणमस्ति नरिका मूले उक्तं नरकान् कायति इति नरिका इति नरकान् नैव क्षन्तव्यः नरकान् इति न नरान् कायति इति नरिका इति अस्ति कथयति व्याख्यात कै शब्दे इति धातुः आदेच उपदेशेषिति इति आत्वे आदेच उपदेशेषिति इति सूत्रम् अग्रे पठिष्यते एतेन आत्वं भवति नाम कै इत्यत्र विद्यमानः यः ऐ इति वर्णः तस्य स्थाने आ इति भवति का ततः आतोऽनुपसर्गे कः इति कप्रत्यये एवं खलु एतेन कप्रत्ययः विधीयते कै का कथयति आतो लोप इति च इत्यनेन आल्लोपः भवति क्षन्तव्यः कै इति आत्वानन्तरं का स्थितिः का क एवं खलु आतो लोप इति च इत्यनेन आलोपः क एवं खलु नैव परन्तु आतोऽनुपसर्गे कः इत्यस्य अ अवशिष्यते एवं ककारस्य इति संज्ञा भवति अतः किमायातं क अ का इत्येव खलु आयातं कथयति उपपदसमासः नाम नर इति उपपदमपि स्वीकृतमस्ति खलु नरान् कायति कायति इति कै शब्दे इति धातोः रूपं भवति एवं खलु अतः नर कै क आतोऽनुपसर्गे कः इत्यनेन क प्रत्ययः आदेच उपदेशे इत्यनेन आत्वं नर का
अ आदेच उपदेशेषिति इत्यनेन आलोपः नैव आतो लोपे इति च इत्यनेन आलोपः नरक नरक एवं रीत्या उपपदसमासे सति तदेव कथयन्नस्ति सुपो लुक् टाप् नाम उपपदसमासस्य विग्रहे यः सुप् अत्र उत्पन्नः भवति तस्य अथवा यः सुप् अत्र आगतः भवति तस्य लोपः भवति टाप् च प्रत्ययः विधीयते नरक आ इति एवं खलु कथयति अत्रापि ककारस्य प्रत्ययस्थत्वाभावात् प्रत्ययस्थात्कात् इति अप्राप्तौ वचनम् इति अवगम्यते खलु ककारः अत्र प्रत्ययस्थः नास्ति क प्रत्ययः यः विहितः तत्र तु ककारः इति संज्ञकः तस्य तु अ अवशिष्यते यः धातुः स्वीकृतः अत्र कै शब्दे तस्य ककारः श्रूयमाणः अस्ति क्व नरक इति शब्दे समीचीनम् अतः तस्मात् ककारात् प्राक्तनः यः अकारः तस्य अकारस्य तत्र इत्थं भवति सम्यक् सूत्रेण न प्राप्यमाणमासीत् एतेन वार्तिकेन विधीयते अतः नरिका इति सिद्ध्यति इति भावः समीचीनम् इति वार्तिकस्य उदाहरणद्वयम् अस्माभिः साधितम् अग्रे वार्तिकम् अत्र वर्तते तत्र वार्तिकम् इत्थमस्ति त्यक्त्यपोश्च इत्यस्ति तत्र त्यक्त्यपोः इति एकं पदं भवति सप्तम्यन्तं भवति च इति च अपरं पदं भवति अव्ययपदं सम्यक् तत्र वार्तिकस्य अर्थः उच्यते त्यगन्ते त्यबन्ते च प्रत्ययस्थात् कात् पूर्वस्य त्यगन्ते त्यबन्ते च प्रत्ययस्थात् कात् पूर्वस्य अकारस्य इत्थं वक्तव्यम् इत्यर्थः एवं खलु नाम तत्र आप् यदा परतः भवति तदा त्यक् प्रत्ययान्तः त्यप् प्रत्ययान्तश्च यः शब्दः तादृशस्य त्यगन्तस्य त्यबन्तस्य च तत्र नाम तादृशः शब्दः यः त्यगन्तः त्यबन्तः वा वर्तते तस्मिन् शब्दे प्रत्ययस्थः यः ककारः तस्मात् ककारात् पूर्वस्य अकारस्य इत्थं स्यात् इति अस्य सूत्रस्य अर्थः इतोपि क्षन्तव्य इति वार्तिकस्य अर्थः इतोपि वार्तिकस्य अर्थस्पष्टता अस्माभिः तत्र उदाहरणेषु द्रक्ष्यते एवं तदेव उक्तं खलु त्यबन्ते च प्रत्ययस्थात् कात् पूर्वस्य नाम शब्दः त्यगन्तः त्यक् इति प्रत्ययान्तः त्यप् इति वा प्रत्ययान्तः अपेक्षितः कश्चन शब्दः तस्मिन् शब्दे प्रत्ययस्थः यदि ककारः तस्मात् ककारात् पूर्वं विद्यमानस्य अकारस्य इत्थं वक्तव्यम् इति वार्तिकस्य अर्थो भवति सम्यक् कथयति उदीजामातस्थाने इति विकल्पस्य अपवादः नाम यद्यपि एतेन यत् कार्यं कर्तव्यं तत् कार्यं तु प्रत्ययस्थात् कात् पूर्वस्यादिदाप्यसुखः इत्यनेनैव खलु सिद्ध्यति तर्हि किमर्थमिदं वाक्यम् इति चेत् उदीजामातस्थाने यकपूर्वायाः इति एकं सूत्रम् अग्रे अस्माभिः पठिष्यते तस्य सूत्रस्य इदं वार्तिकम् अपवादभूतं भवति
तेन सूत्रेण किमुच्यते, याकापूर्वस्य नाम या का इति एतद्द्वयपूर्वकस्य स्त्रीप्रत्ययस्य अकारस्य स्थाने यः अकारः, स्त्रीप्रत्ययस्य आकारस्य स्थाने यः अकारः, तस्य कात् पूर्वस्य इत्वं विकल्पेन भवति यदा आप् परतः भवति तदा इति पठिष्यते अग्रे। तस्य सूत्रस्य अत्र प्रकृते त्यक्त्यपोः त्यगन्तत्यबन्तविषये एव प्रवृत्तिः न स्यात्, तदर्थम् इदम् इत्वम् आरब्धं वर्तते। यतोहि उदीचामातस्थाने इत्यनेनापि यद्यपि इत्वं क्रियते, परन्तु तेन विकल्पेन इत्वं क्रियते। अस्माकम् अत्र विकल्पः नापेक्षितः, नित्यमेव इत्वम् अपेक्षितम्। समीचीनम्। तत्र उदाहरणं पश्यामः अधुना। कथं त्यगन्तत्वं लभ्यते, कथं वा त्यबन्तत्वं लभ्यते, क्व च प्रत्ययस्थः तत्र ककारः श्रूयते, कथं श्रूयते इति सर्वं वयम् अधुना द्रक्ष्यामः। उदाहरणे स्फुटीभविष्यति। कथयति दाक्षिणात्यिकेति, मूले उदाहरणं साधितं। दाक्षिणात्यिका कथयति दक्षिणस्यां दिशि अदूरे इति विग्रहे एते अर्थाः अथवा कथमे एवम् अर्थः विग्रहाः लभ्यन्ते इत्यादिकं सर्वं वयम् अग्रे पठिष्यामः। कथयति इति विग्रहे दक्षिणादाच् इति आच्, दक्षिणशब्दात् आच् इति प्रत्ययः भवति। तद्धितश्च सर्वविभक्ति इति अव्ययत्वं, नाम दक्षिणा सवर्णदीर्घे सति दक्षिणा इति शब्दः सिद्धो भवति, अव्ययभूतः सः। कथयति तस्मात् दक्षिणाशब्दात्, अर्थात् सः दक्षिणा इति शब्दः यः सिद्धः तद् कथयति अग्रे, दक्षिणाशब्दात् भवाद्यर्थे, नाम दक्षिणा भवः इत्यस्मिन् अर्थे, नाम दक्षिणा इति अव्ययम् अस्ति, दक्षिणस्यां दिशि अदूरे नाम समीपे एव इत्येतस्मिन् अर्थे प्रयुज्यमानं दक्षिणा इति अव्ययं। तस्मात् तत्र भवः इत्येतस्मिन् अर्थे तद्धितेषु पुनः एकं सूत्रं पठिष्यते, दक्षिणा पश्चात् पुरसस्त्यक् इति, तेन सूत्रेण त्यक् इति प्रत्ययः विधीयते। तदग्रे पठिष्यते सम्यक्। दक्षिणा त्या, सम्यक्। इदानीं त्यक् अस्ति कित्, तस्य अकारः तत्र ककारः यः वर्तते तस्य इतुसंज्ञा भवति, त्य इत्येव अवशिष्यते। तर्हि का स्थितिः जायते, दक्षिणात्य, दक्षिणात्य इत्यवस्थायां तत्र त्यक् कित् अस्ति इति कृत्वा व्याख्याता अग्रे कथयन्नस्ति, किति च आदिवृद्धिः। इदमपि सूत्रम् अग्रे तद्धितेषु पठिष्यते। किति च इत्यनेन सूत्रेण आदिवृद्धिः भवति, नाम दकारोत्तरवर्ती यः अकारः वर्तते तस्य स्थाने आकारः आगच्छति। अतः दाक्षिणात्य इति भवति। कथयति दाक्षिणात्यशब्दात् टाप्, सम्यक्। का स्थितिः जाता, तत्र दाक्षिणात्या इति स्थितिः जाता, एवं खलु। ततः स्वार्थिकः कः, सम्यक्। दाक्षिणात्या क इति स्थितिः जाता, एवं खलु। अग्रे कथयति केणः इति टापो ह्रस्वः इति। अणि परतः के परतः अणः ह्रस्वः भवति। अत्र स्वार्थे क प्रत्ययः क परतः अस्ति, अतः ततः पूर्वं टापः सकाशात् लब्धः यः आ इति वर्णः तस्य ह्रस्वः भवति। किं लभ्यते, दाक्षिणात्य का इति जातम्, एवं खलु। नैव, दाक्षिणात्य क इति जातम्, एवं खलु। पुनश्टाप्, पुनः टाप् प्रत्ययः भवति स्त्रीत्वविवक्षायाम्। अतः दाक्षिणात्यक आ, सवर्णदीर्घः दाक्षिणात्यक, सम्यक्। अधुना अत्र त्यबन्तात् कप्रत्ययः विहितः वर्तते, अतः इत्वं भवति। केन, त्यक्त्यपोश्च इत्यनेन। अतः दाक्षिणात् य इका दाक्षिणाचिका इति सिद्ध्यति। तदेव उक्तम् इत्वमिति भावः इति।
अग्रे उक्तं दक्षिणस्यां दिशि भव इति विग्रहे दक्षिणाशब्दात् टाबन्तादेव त्यकन् इति मतं तु प्रौढमनोरमायां दूषितम्। केचन एवं व्युत्पत्तिम् अत्र प्रकटयन्ति दक्षिणस्यां दिशि इति। ततः दक्षिणाशब्दादेव तत्र त्यकन् प्रत्ययं विधाय साधयन्ति। तथा न, अत्र सा अयुक्ता प्रक्रिया वर्तते, तथा न वक्तव्यमिति प्रौढमनोरमायां तत्र दूषणं कृतं वर्तते इति उक्तं। सम्यक्। ततः अग्रे वर्तते इहच्चिका इति। सम्यक्। तत्र अव्ययात् त्यप् इत्यपि अग्रे एव पठिष्यते। इति त्यप् एतेन त्यप् प्रत्ययः भवति। इह इति अव्ययं वर्तते खलु, त्यप् इति प्रत्ययः भवति। तत्र तत्रभवः अथवा तद्धितेषु कस्मिंश्चित् अर्थविशेषे तद् अग्रे पठिष्यते। तर्हि इह त्या इति स्थितिः जायते। टाप् प्रत्ययः इहत्य आ सवर्णदीर्घः भवति। इहत्य स्वार्थिकः कः, स्वार्थिकः कः प्रत्ययः अपि तत्र तद्धितेषु अग्रे पठिष्यते अस्माभिः। का स्थितिः जाता? इहत्याक, केणः इति ह्रस्वः, इहत्यक, पुनः टाप् इहत्यका। अस्याम् अवस्थायां त्यक्त्यपोश्च इत्यनेन ककारात् पूर्वं विद्यमानस्य अकारस्य इत्वम्। इहच्चिका सुप्रत्ययः हल्ङ्यानसोर्लोपे सति इहच्चिका इति रूपं सिद्धं भवति। समग्रां रूपसिद्धिं दृष्ट्वा भवद्भिः अनुभूतं स्यात् यद् इदम् इत्थं तु प्रत्ययस्थातकात् पूर्वं स्यादिदाप्यसुखः इत्यनेन एव भवितुमर्हति स्म। अस्य वार्तिकस्य अपेक्षा का इति चेत् तस्य पूर्वमेव स्पष्टीकरणं व्याख्यात्रा उक्तमेव। पठिष्यमाणेन उदीचामातस्थाने यकपूर्वायाः इति इत्वविकल्पेन इति इत्वविकल्पः यः सः अत्र प्राप्तः भवति स्म तेन सूत्रेण, परन्तु विकल्पः अत्र नापेक्षितः, नित्यदैव इत्वम् अपेक्षितम् इत्येतदर्थम् अत्र अयम् आरम्भः वार्तिककृता कृतः। सम्यक्। इति इत्वविधायकं सूत्रं प्रत्ययस्थातकात् पूर्वं स्यादिदाप्यसुखः, तत्र विद्यमानानि प्रत्युदाहरणानि, तत्र विद्यमानम् इदं वार्तिकद्वयञ्च अस्माभिः पठितम्। समीचीनम्। अधुना वयम् अग्रे अग्रिमं सूत्रम् अत्र पठामः। निषेधविधायकं सूत्रं वर्तते, नाम इत्वस्य निषेधः एतेन उच्यते। सूत्रं च भवति एवं नयासयोः इति। न इति अव्ययपदं भवति, यासयोः इति तत्र षष्ठीविभक्तेः द्विवचनान्तं भवति। या च सा च, यासे, तयोः, यासयोः, एवं विग्रहः अत्र अस्माभिः ज्ञास्यते। अस्तु, व्याख्याता किं कथयति, सूत्रार्थं प्रति कथं नयन् अस्ति अस्मान् इति पश्यामः। कथयति नात्र कृतटापोः प्रथमान्तयोर्निर्देशः। एवं खलु, नाम टाप् विहितः, टापि सति यद् इति शब्दस्य या इति रूपं भवति, शब्दाधिकारे साधितं। ततश्च तत्र तद् शब्दादपि टापि सति सा इति रूपं भवति, शब्दाधिकारे साधितं हलन्तस्त्रीलिङ्गेषु। एवं खलु, अतः तयोः अत्र प्रथमान्तनिर्देशः वर्तते इति नास्ति इति उच्यते। नाम तथा नास्ति। कथयति यत्तदोः इत्येव विवक्षितमिति भाष्ये स्पष्टं। नाम अत्र
यद् अपि च तद् इत्येतत् शब्दद्वयमेव विवक्षितं वर्तते इति भाष्यकारेण उच्यते। कथयति प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यतः अतः इति इदिति च अनुवर्तते। सम्यक्। तदाह यत्तदोरिति मूले सूत्रार्थः द्रष्टव्यः। यत्तदोः अस्य अर्थात् अकारस्य यद् अपि च तद् इत्यनयोः द्वयोः शब्दयोः यः अकारः भवति तस्य अकारस्य इन्न स्यात्, नाम इत् इति न स्यात्, इदादेशो न भवति इति उच्यते। एवं खलु। नाम तस्य अकारस्य इकारादेशः न भवति सत्सु निमित्तेष्वपि। प्रत्ययस्थातकात् इत्यस्य सूत्रस्य निमित्तानि सन्ति चेदपि इत्त्वं न भवति इति उक्तम्। एवं खलु। ततः कथयति अग्रे। यत्ततोः अस्य इन्न स्यात् इत्युक्तमेव अग्रे कथयति उदाहरति यकासका इति मूले पश्यन्तु यकासका कथयति अव्ययसर्वनाम्नामगजप्राक्टेः इति यत्तच्छब्दयोष्टेः प्रागगजिसौ चिदाद्यत्वं पररूपं टाप् हल्ज्ञानसुलोपः। एवं किल। अव्ययसर्वनाम्नामगजप्राक्टेः इत्यनेन एकत्र चिन्तयितुं शक्यते, अन्यत्र समाना प्रक्रिया अस्ति। यकारतकारयोः भेदः तावदेव। यद् इत्यत्र पश्यन्तु अकच् विहितः य अक् अद् यकद् एवमेव त् अक् अद् तकद् एवं भवति खलु। कथयति इति यत्तच्छब्दयोः टेः प्रागकचि यकत् तगद् यकद् तकद् इति खलु सिद्धं। सौ सुप्रत्ययः भवति। चिदाद्यत्वं नाम चिदादिनामः इत्यनेन अन्ते विद्यमानस्य अकारस्य अत्वं भवति। वा न वा। का स्थितिः जायते। यक आसु तक आसु पररूपं यकसु तकसु टाप् यक आसु तक आसु स्त्रीत्वविवक्षायां टाप् स च प्रातिपदिकादेव भवति। कथयति तर्हि टापि सवर्णदीर्घः कृतः खलु। यकासु तकासु तत्र तदोस्ससावनन्त्ययोः इति शब्दाधिकारे यत् सूत्रं पठितं तेन तकारस्य सकारादेशः अपि। अतः यकासु सकासु हल्ङ्यादिना सुलोपः यकासका इति रूपद्वयं भवति। एवं खलु। तदेव कथयन्नस्ति व्याख्यातः तच्छब्दे तदोस्ससावनन्त्ययोः इति तकारस्य सकारः इति उक्तमेव। पूर्वं च सूत्रं पठितमित्यपि स्मारितमेव। कथयति उभयत्रापि प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इति प्राप्तम् इत्त्वमत्र सूत्रे निषेध्यते। यत् इत्त्वं प्राप्तं भवति तस्य निषेधः अत्र उच्यते। अन्यथा यिकासिका इति रूपं भवति स्म। तत्तु अनिष्टं रूपं। रूपं तु द्वयमेव अपेक्षितं, न एकविधमेव रूपम् अपेक्षितं। यका इत्येव यिका इति नापेक्षितम्। एवमेव सका इत्येव सिका इति तु नापेक्षितम्। एवं किल। अग्रे उच्यते अथ नयासयोः इत्यत्र प्रथमान्तानुकरणत्वे किं बाधकम् इत्यतः आह इति। नाम नयासयोः इत्यत्र यासा इति प्रथमान्तं यद् निष्पन्नं रूपं भवति यद् इति शब्दस्य स्त्रियां या एवमेव तद् इत्यस्य स्त्रियां सा इति तयोः अनुकरणं यदि अत्र क्रियेत तर्हि समस्या का अस्ति चेत् एकवचने एव इत्थस्य निषेधः स्यात्। द्विवचने नाम प्रथमाविभक्तेः एकवचने एव इत्थस्य निषेधः स्यात्। द्वितीयाविभक्तेः एकवचनादिषु अथवा प्रथमाविभक्तेः एकवचनेतरस्थलेषु इत्थस्य निषेधः न स्यात्। अतः तत्र कथयति यकां तकां द्विवचने यां ताम् इति रूपं वदामः खलु। तत्र अकचि सति
यका यकां तकाम् इति भवति खलु। अतः तत्र यदि सूत्रे यासयोः यासा इति प्रथमान्तयोः एव निर्देशः मन्येत तर्हि द्वितीयाविभक्तेः एकवचने तु इत्वं स्यात्। यिकां सिकाम् इति अनिष्टं रूपं स्यात्, तदिदम् अनिष्टं रूपं न स्यात्। एतदर्थं तत्र अस्माभिः किं कर्तव्यमिति चेत् यासा इति इत्यत्र प्रथमान्तनिर्देशः नास्ति, प्रथमान्तस्य अनुकरणं तन्नास्ति इति भाष्ये प्रतिपादितम् अङ्गीकर्तव्यम्। अस्तु, सामान्यतया स्त्रीतुस्फोरणाय तथा तत्र पठितं वर्तते इत्येव विशेषः। अस्तु, अग्रे पुनः एकं वार्तिकमस्ति। निषेधः परमेव वार्तिकं वर्तते। व्याख्याता इङ्गितं करोति त्यकनश्च निषेधः इति मूले उक्तं खलु, त्यकनश्च निषेधः इति तत्र त्यकनः इति एकं पदं भवति षष्ठ्यन्तं, च इति अव्ययपदं भवति, निषेधः इति च प्रथमान्तं पदं भवति। त्यकनः च निषेधः वक्तव्यः। कोऽर्थः कथयति व्याख्याता, त्यकन् प्रत्ययान्तस्यापि प्रत्ययस्थात्कात् इति इत्वप्रतिषेधो वक्तव्यः इत्यर्थः। एवं खलु, उदाह्रियते, उदाहरणद्वयमुपस्थाप्यते, उपत्यका अधीत्यका। कथयति उपत्यका अधीत्यकेति कथयति उपाधिभ्यां त्यकन्नासन्नारूढयोः इति अग्रे पठिष्यते सूत्रम्। एतेन उच्यते उप अधि इति आभ्यां त्यकन् इति प्रत्ययः भवति आसन्न आसन्नारूढयोः अर्थयोः इति उच्यते। अतः उप अधि त्यकन्, त्यकनः त्यका इति अवशिष्यते। उपत्यका अधीत्यका, सम्यक् कथयति टाप्, उपत्यका आ अधीत्यका आ, सवर्णदीर्घः, उपत्यका अधीत्यका, सोर्हल्ङ्यादिलोपः, उपत्यका अधीत्यका इति भवति। अतः प्रकृते अपि प्रत्ययस्थातकात् इत्यनेन इत्वं प्राप्तं भवति, तस्य निषेधः त्यकनश्च निषेधः इत्यनेन उच्यते। व्याख्याता कथयति उपत्यकार्द्रेरासन्न भूमिरूर्ध्वमधीत्यका इति। तत्र एषु अस्मिन् अर्थे एतत् शब्दद्वयं प्रयुज्यते इति भावः। उपत्यका आर्द्रेरासन्न नाम क्षन्तव्यः, अद्रेरासन्न नाम अद्रेः नाम पर्वतस्य आसन्ना भूमिः, नाम समीपस्था भूमिः या भवति सा उपत्यका इत्युच्यते। अथवा अद्रेरासन्न, आसन्ना नाम समीपस्था इत्येव खलु, अथवा तत्र विद्यमाना वा, एवं वक्तुं शक्यते किल। आसन्नः निकटः एवं समीपस्थः, सम्यगेव मया उक्तं, नाम कोशः दृष्टः। अस्तु, ऊर्ध्वम् अधीत्यका नाम पर्वतस्य ऊर्ध्वभागे अथवा ऊर्ध्वभागे विद्यमाना भूमिः सा अधीत्यका इति वा नाम इति एतत् शब्दद्वयस्य अर्थः अत्र अस्माभिः ज्ञेयः इति भावः। समीचीनम्। अग्रे उच्यते ननु त्यकन्विधौ अकारस्य उच्चारणसामर्थ्यादेव इत्वन्न भवति, अन्यथा चीकनमेव विदध्यात्। यदि अत्र प्रत्ययः अस्ति खलु, त्यकन् इति प्रत्ययः, तत्र उच्चारणसामर्थ्यादेव इत्थं न भवति, वा न वा।
यतोहि इत्थनिषेधः यदि न अभीप्सितः स्यात्, इत्थं तत्र अपेक्षितं स्यात् तर्हि चिकन् इत्येव कथयति स्म सूत्रे। उपादिभ्यां चिकन्नासन्नारूढयोः इत्येवं प्रत्ययं कथयति स्म, परन्तु तथा न। तदेव अत्र आक्षेपः एषः उपस्थाप्यमानः वर्तते पूर्वपक्षिणा। नाम चिकन् विधौ अकारस्य उच्चारणसामर्थ्यादेव इत्थं न भवति, अन्यथा तिगनमेव विदध्यात्। अतः किं तन्निषेधेन, अतः तस्य निषेधेन किं प्रयोजनम् इति चेत् मैवम् तथा न वक्तव्यं। कुतः पञ्चोपत्यको ग्रामः इत्यत्र अकारश्रवणार्थत्वादित्यलं पञ्च उपत्यकाः सन्ति यस्मिन् ग्रामे, सः ग्रामः पञ्चोपत्यकः ग्रामः इति इत्यत्र यकारात् परतः इकारः नेष्टः। अतः त्यकनी यकारात् परतः इकारं पठितुं न शक्यते, यतोहि तत्र सर्वथापि तस्मात् परतः विद्यमानस्य अकारस्य इत्थं नेष्टं प्रकृते प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन प्राप्यमाणः आसीत्, परन्तु तस्य त्यगनश्च निषेधः इत्यनेन निषेधः उक्तः इति भावः। समीचीनम्। ततः अग्रे उच्यते। किमुच्यते चेत् वार्तिकमस्ति अग्रे। व्याख्याता तत्र इङ्गितं करोति आशिषीति, मूले उक्तम् आशिषिवुनश्चन इति। तत्र आशिषि इति सप्तम्यन्तं, वुनः इति षष्ठ्यन्तं, च इति अव्ययपदं, न इत्यपि अव्ययपदम्। वार्तिकस्य अर्थः उच्यते। किम्? आशिषि यो वुन्, नाम आशीर्वादार्थे यः वुन् प्रत्ययः विधीयते, आशिषि च इत्यनेन सूत्रेण विधीयते। तत् सूत्रमग्रे पठिष्यते, अत्र व्याख्यायां तु स्मरिष्यते। कथयति आशिषि यो वुन्, तस्य योऽयम् अकादेशः, युवोरणाकौ इत्यनेन अकादेशः खलु क्रियते। योऽयम् अकादेशः तदकारस्य, नाम तस्य यः अकारः वर्तते तस्य प्रत्ययस्थात् कात्, नाम प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इति इत्थं नेति वक्तव्यमित्यर्थः। तेन प्राप्तम् इत्थं न भवति इत्यर्थः। सम्यक् उदाह्रियते। जीवका भवका इत्युदाहरणद्वयं प्रस्तूयते। कथयति जीवतात् भवतात् इत्यर्थः। कोऽर्थः? जीवका तत्र आशीर्वादार्थे वुन् प्रत्ययः वर्तते, नाम जीवतात् भवतात् तत्र एवं रीत्या आशीर्वादार्थः गम्यते इति। तत्र लोट् तातङि परतः लोट् लकारस्य रूपम् एवं श्रूयते खलु, जीवतु जीवतात्, भवतु भवतात्, नाम विकल्पेन रूपं तत्र श्रूयते खलु तातङि सति, एवं किल। तुय्योस्तातङ्गाशिष्यन्यतरस्याम् इत्यत्र पठिष्यते, नाम अर्थकथनाय यत् पदद्वयं प्रयुक्तं तद्विषयमया उच्यमानं वर्तते। जीवतात् भवतात् कथयति जीवधातोः भूधातोश्च आशिषि इति वुन्, एवं खलु। जीवभू भू वु भो वु गुणः अकादेशः उभयत्रापि जीव अक भव अक इति स्थितिः जायते। योरनाको इति तस्य अकादेशः। सम्यक्। सार्वधातुकार्धधातुकयोः इति भूधातोः ऊकारस्य गुणः अवादेशश्च तदुक्तमेव। अतः अत्रापि प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यत्र उदाहरणद्वये अपि जीवका भवका इत्यत्र अकारस्य इत्थं प्राप्तं, परन्तु तद् आशिषिवुनश्चन इत्यनेन निषिध्यते। अतः जीवका भवका इत्येव भवति। अयं निषेधः यदि न स्यात् तर्हि जीविका भविका इति अनिष्टं रूपं स्यात् इति भावः। सम्यक्। अग्रे अत्र इतोपि निषेधः परं वार्तिकं वर्तते, तद्वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनः पाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।